श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। चतुर्थः सर्गः लंकापुरी प्रवेशः स निर्जित्य पुरीं श्रेष्ठां लंकां तां कामरूपिणीं स निर्जित्य पुरीं श्रेष्ठां लंकां तां कामरूपिणीं विक्रमेण महातेजा हनुमान् कपिसत्तमः विक्रमेण महातेजा हनुमान् कपिसत्तमः स निर्जित्य पुरीं श्रेष्ठां लंकां तां कामरूपिणीं विक्रमेण महातेजा हनुमान् कपिसत्तमः अध्वारेण महाबाहुः प्राकारम् अभिपुप्लुवे अध्वारेण महाबाहुः प्राकारम् अभिपुप्लुवे निशिलंका महासत्त्वः विवेश कपिकुञ्जरः निशिलंका महासत्त्वः विवेश कपिकुञ्जरः अध्वारेण महाबाहुः प्राकारम् अभिपुप्लुवे निशिलंका महासत्त्वः विवेश कपिकुञ्जरः प्रविश्य नगरीं लंकां कपिराजहितङ्करः प्रविश्य नगरीं लंकां कपिराजहितङ्करः चक्रेथ पादं सव्यं च शत्रूणां सतुमूर्धनि चक्रेथ पादं सव्यं च शत्रूणां सतुमूर्धनि प्रविश्य नगरीं लंकां कपिराजहितङ्करः चक्रेदपादं सव्यं च शत्रूणां सतुमूर्धनि प्रविष्टसत्त्वसम्पन्नः निशायां मारुतात्मजः प्रविष्टसत्त्वसम्पन्नः निशायां मारुतात्मजः स महापथमास्थाय मुक्तपुष्पविराजितं स महापथमास्थाय मुक्तपुष्पविराजितं प्रविष्ट सत्त्वसम्पन्नः निशायां मारुतात्मजः स महापदमास्ताय मुक्तपुष्पविराजितम् ततस्तु तां पुरीं लंकां रम्याम् अभिययौ कपिः ततस्तु तां पुरीं लंकां रम्याम् अभिययौ कपिः हसितोत्कृष्टनिनदैः तूर्यघोषपुरस्सरैः हसितोत्कृष्टनिनदैः तूर्यघोषपुरस्सरैः ततस्तु तां पुरीं लंकां रम्याम् अभिययौ कपिः
हसितोत्कृष्टनिनदैः तूर्यघोषपुरःसरैः वज्राङ्कुशनिकाशैश्च वज्राङ्कुशनिकाशैश्च वज्रजालविभूषितैः वज्रजालविभूषितैः वज्राङ्कुशनिकाशैश्च वज्राङ्कुशनिकाशैश्च वज्रजालविभूषितैः वज्रजालविभूषितैः गृहमुख्यै पुरीरम्या गृहमुख्यै पुरीरम्या बभासे द्यौरिवाम्बुधैः बभासे गौरिवाम्बुदैः गृहमुख्यै पुरीरम्या गृहमुख्यै पुरीरम्या बभासे द्यौरिवाम्बुधैः बभासे गौरिवाम्बुदैः वज्राङ्कुशनिकाशैश्च वज्रजालविभूषितैः गृहमुख्यै पुरीरम्या बभासे गौरिवाम्बुदैः प्रज्ज्वाल तदालङ्का प्रज्ज्वाल तदालङ्का रक्षो गणगृहैशुभैः रक्षो गणगृहैशुभैः प्रज्ज्वाल तदालङ्का प्रज्ज्वाल तदालङ्का रक्षो गणगृहैशुभैः रक्षो गणगृहैशुभैः सिताभ्रसदृशैश्चित्रैः शिलाभ्रसदृशैश्चित्रैः पद्मस्वस्तिकसंस्थितैः पद्मस्वस्तिकसंस्थितैः सिताभ्रसदृशैश्चित्रैः सिताभ्रसदृशैश्चित्रैः पद्मस्वस्तिकसंस्थितैः पद्मस्वस्तिकसंस्थितैः प्रज्ज्वाल तदालङ्का रक्षो गणगृहैशुभैः सिताभ्रसदृशैश्चित्रैः पद्मस्वस्तिकसंस्थितैः वर्धमानगृहैश्चापि वर्धमानगृहैश्चापि सर्वतः सुविभूषिता सर्वतः सुविभूषिता वर्धमानगृहैश्चापि वर्धमानगृहैश्चापि सर्वतः सुविभूषिता सर्वतः सुविभूषिता तां चित्रमाल्याभरणां तां चित्रमाल्याभरणां कपिराजहितङ्करः कविराजहितङ्करः तां चित्रमाल्याभरणां तां चित्रमाल्याभरणां कपिराजहितङ्करः कविराजहितङ्करः वर्धमानगृहैश्चापि सर्वतः सुविभूषिता तां चित्रमाल्याभरणां कविराजहितङ्करः राघवार्थं चरन् श्रीमान् राघवार्थं चरन् श्रीमान् ददर्श च ननन्द च ददर्श च ननन्द च राघवार्थं चरन् श्रीमान् राघवार्थं चरन् श्रीमान् ददर्श च ननन्द च ददर्श च ननन्द च भवनात् भवनं गच्छन् भवनात् भवनं गच्छन् ददर्श पवनात्मजः ददर्श पवनात्मजः भवनात् भवनं गच्छन् भवनात् भवनं गच्छन् ददर्श पवनात्मजः ददर्श पवनात्मजः राघवार्थं चरन् श्रीमान् ददर्श च ननन्द च भवनात् भवनं गच्छन् ददर्श पवनात्मजः विविधाकृतिरूपाणि विविधाकृतिरूपाणि भवनानि ततस्ततः भवनानि ततस्ततः विविधाकृतिरूपाणि विविधाकृतिरूपाणि भवनानि ततस्ततः भवनानि ततस्ततः शुश्रावमधुरं गीतम् शुश्रावमधुरं गीतम् त्रिस्थानस्वरभूषितम् त्रिस्थानस्वरभूषितम् शुश्रावमधुरं गीतम् शुश्रावमधुरं गीतम् त्रिस्थानस्वरभूषितम् त्रिस्थानस्वरभूषितम् विविधाकृतिरूपाणि भवनानि ततस्ततः शुश्रावमधुरं गीतम् त्रिस्थानस्वरभूषितम् स्त्रीणां मदसमृद्धानां श्रीणामदसमृद्धानां दिवि चापि
चाप्सरसामिव दिविचाप्सरसामिव स्त्रीणां मदसमृद्धानां स्त्रीणामदसमृद्धानां दिवि चाप्सरसामिव दिविचाप्सरसामिव शुश्रावकाञ्चीनिनदम् शुश्रावकाञ्चीनिनदम् नूपुराणां च निस्वनम् नूपुराणां च निस्वनम् शुश्रावकाञ्चीनिनदम् शुश्रावकाञ्चीनिनदम् नूपुराणां च निस्वनम् नूपुराणां च निस्वनम् स्त्रीणामदसमृद्धानां दिवि चाप्सरसामिव शुश्रावकाञ्चीनिनदम् नूपुराणां च निस्वनम् सोपाननिनदांश्चैव सोपाननिनदांश्चैव भवनेषु महात्मनां भवनेषु महात्मनां सोपाननिनदांश्चैव सोपाननिनदांश्चैव भवनेषु महात्मनां भवनेषु महात्मनाम् आस्फोटितनिनादांश्च आस्फोटितनिनादांश्च श्वेलितांश्च ततस्ततः श्वेलितांश्च ततस्ततः आस्फोटितनिनादांश्च आस्फोटितनिनादांश्च श्वेलितांश्च ततस्ततः श्वेलितांश्च ततस्ततः सोपाननिनदांश्चैव भवनेषु महात्मनाम् आस्फोटितनिनादांश्च श्वेलितांश्च ततस्ततः शुश्रावजपतां तत्र शुश्रावजपतां तत्र मन्त्रान् रक्षो गृहेषु वै मन्त्रान् रक्षो गृहेषु वै शुश्रावजपतां तत्र शुश्रावजपतां तत्र मन्त्रान् रक्षो गृहेषु वै मन्त्रान् रक्षो गृहेषु वै स्वाध्यायनिरतांश्चैव स्वाध्यायनिरतांश्चैव यातु दानान् ददर्शसः यातु दानान् ददर्शसः स्वाध्यायनिरतांश्चैव स्वाध्यायनिरतांश्चैव यातु दानान् ददर्शसः यातु दानान् ददर्शसः शुश्रावजपतां तत्र मन्त्रान् रक्षो गृहेषु वै स्वाध्यायनिरतांश्चैव यातु दानान् ददर्शसः रावणस्तव संयुक्तान् रावणस्तव संयुक्तान् गर्जतो राक्षसानपि गर्जतो राक्षसानपि रावणस्तव संयुक्तान् रावणस्तव संयुक्तान् गर्जतो राक्षसानपि गर्जतो राक्षसानपि राजमार्गं समावृत्य राजमार्गं समावृत्य स्थितं रक्षो बलं महत् स्थितं रक्षो बलं महत् राजमार्गं समावृत्य राजमार्गं समावृत्य स्थितं रक्षो बलं महत् स्थितं रक्षो बलं महत् रावणस्तव संयुक्तान् गर्जतो राक्षसानपि राजमार्गं समावृत्य स्थितं रक्षो बलं महत् ददर्श मध्यमे गुल्मे ददर्श मध्यमे गुल्मे राक्षसस्य चरान् बहून् राक्षसस्य चरान् बहून् ददर्श मध्यमे गुल्मे ददर्श मध्यमे गुल्मे राक्षसस्य चरान् बहून् राक्षसस्य चरान् बहून् दीक्षितान् जटिलान् मुण्डान् दीक्षितान् जटिलान् मुण्डान् गोजिनाम्बरवाससः गोजिनाम्बरवाससः दीक्षितान् जटिलान् मुण्डान् दीक्षितान् जटिलान् मुण्डान् गोजिनाम्बरवाससः गोजिनाम्बरवाससः ददर्श मध्यमे गुल्मे राक्षसस्य चरान् बहून् दीक्षितान् जटिलान् मुण्डान् गोजिनाम्बरवाससः दर्भमुष्टिप्रहरणान् दर्भमुष्टिप्रहरणान् अग्निकुण्डायुधांस्तथा अग्निकुण्डायुधांस्तथा दर्भमुष्टिप्रहरणान् दर्भमुष्टिप्रहरणान्
अग्निकुण्डायुधांस्तथा अग्निकुण्डायुधांस्तथा कूटमुद्गरपाणींश्च कूटमुद्गरपाणींश्च दण्डायुधधरानपि दण्डायुधधरानपि कूटमुद्गरपाणींश्च कूटमुद्गरपाणींश्च दण्डायुधधरानपि दण्डायुधधरानपि दर्भमुष्टिप्रहरणान् अग्निकुण्डायुधांस्तथा कूटमुद्गरपाणींश्च दण्डायुधधरानपि एकाक्षानेककर्णांश्च एकाक्षानेककर्णांश्च लम्बोदरपयोधरान् लम्बोदरपयोधरान् एकाक्षानेककर्णांश्च एकाक्षानेककर्णांश्च लम्बोदरपयोधरान् लम्बोदरपयोधरान् करालान् भुग्नवक्त्रांश्च करालान् भुग्नवक्त्रांश्च विकटान् वामनांस्तथा विकटान् वामनांस्तथा करालान् भुग्नवक्त्रांश्च करालान् भुग्नवक्त्रांश्च विकटान् वामनांस्तथा विकटान् वामनांस्तथा एकाक्षानेककर्णांश्च लम्बोदरपयोधरान् करालान् भुग्नवक्त्रांश्च विकटान् वामनांस्तथा धन्विनः खड्गिनश्चैव धन्विनः खड्गिनश्चैव शतघ्निमुसलायुधान् शतघ्निमुसलायुधान् धन्विनः खड्गिनश्चैव धन्विनः खड्गिनश्चैव शतघ्निमुसलायुधान् शतघ्निमुसलायुधान् परिघोत्तमहस्तांश्च परिघोत्तमहस्तांश्च विचित्रकवचोज्ज्वलान् विचित्रकवचोज्ज्वलान् परिघोत्तमहस्तांश्च परिघोत्तमहस्तांश्च विचित्रकवचोज्ज्वलान् विचित्रकवचोज्ज्वलान् धन्विनः खड्गिनश्चैव शतघ्निमुसलायुधान् परिघोत्तमहस्तांश्च विचित्रकवचोज्ज्वलान् नातिस्थूलान् नातिकृशान् नातिस्थूलान् नातिकृशान् नातिदीर्घातिह्रस्वकान् नातिदीर्घातिह्रस्वकान् नातिस्थूलान् नातिकृशान् नातिस्थूलान् नातिकृशान् नातिदीर्घातिह्रस्वकान् नातिदीर्घातिह्रस्वकान् नातिगौरान् नातिकृष्णान् नातिगौरान् नातिकृष्णान् नातिकुब्जान्न वामनान् नातिकुब्जान्न वामनान् नातिगौरान् नातिकृष्णान् नातिगौरान् नातिकृष्णान् नातिकुब्जान्न वामनान् नातिकुब्जान्न वामनान् नातिस्थूलान् नातिकृशान् नातिदीर्घातिह्रस्वकान् नातिगौरान् नातिकृष्णान् नातिकुब्जान्न वामनान् विरूपान् बहुरूपांश्च विरूपान् बहुरूपांश्च सुरूपांश्च सुवर्चसः सुरूपांश्च सुवर्चसः विरूपान् बहुरूपांश्च विरूपान् बहुरूपांश्च सुरूपांश्च सुवर्चसः सुरूपांश्च सुवर्चसः पताकाध्वनिजश्चैव पताकाध्वनिजश्चैव ददर्श विविधायुधान् ददर्श विविधायुधान् पताकाध्वजिनश्चैव पताकाध्वजिनश्चैव ददर्श विविधायुधान् ददर्श विविधायुधान् विरूपान् बहुरूपांश्च सुरूपांश्च सुवर्चसः पताकाध्वजिनश्चैव ददर्श विविधायुधान् शक्तिवृक्षायुधांश्चैव शक्तिवृक्षायुधांश्चैव पट्टिशाशनिधारिणः पट्टिशाशनिधारिणः शक्तिवृक्षायुधांश्चैव शक्तिवृक्षायुधांश्चैव पट्टिशाशनिधारिणः पट्टिशाशनिधारिणः क्षेपणीपाशहस्तांश्च क्षेपणीपाशहस्तांश्च
ददर्श स महाकपिः ददर्श स महाकविः क्षेपणीपाशहस्तांश्च क्षेपणीपाशहस्तांश्च ददर्श स महाकपिः ददर्श स महाकविः शक्तिवृक्षायुधांश्चैव पट्टिशासनिधारिणः क्षेपणीपाशहस्तांश्च ददर्श स महाकविः स्रग्विणस्त्वनुलिप्तांश्च स्रग्विणस्त्वनुलिप्तांश्च वराभरणभूषिताम् वराभरणभूषितान् स्रग्विणस्त्वनुलिप्तांश्च स्रग्विणस्त्वनुलिप्तांश्च वराभरणभूषितान् वराभरणभूषितान् नानावेशसमायुक्तान् नानावेशसमायुक्तान् यथा स्वैरगतान् बहून् यथा स्वैरगतान् बहून् नानावेशसमायुक्तान् नानावेशसमायुक्तान् यथा स्वैरगतान् बहून् यथा स्वैरगतान् बहून् स्रग्विणस्तनुलिप्तांश्च वराभरणभूषितान् नानावेशसमायुक्तान् यथा स्वैरगतान् बहून् तीक्ष्णशूलधरांश्चैव तीक्ष्णशूलधरांश्चैव वज्रिणश्च महाबलान् वज्रिणश्च महाबलान् तीक्ष्णशूलधरांश्चैव तीक्ष्णशूलधरांश्चैव वज्रिणश्च महाबलान् वज्रिणश्च महाबलान् शतसाहस्रमव्यग्रम् शतसाहस्रमव्यग्रम् आरक्षम् मध्यमम् कपिः आरक्षम् मध्यमम् कपिः शतसाहस्रमव्यग्रम् शतसाहस्रमव्यग्रम् आरक्षम् मध्यमम् कपिः आरक्षम् मध्यमम् कपिः तीक्ष्णशूलधरांश्चैव वज्रिणश्च महाबलान् शतसाहस्रमव्यग्रम् आरक्षम् मध्यमम् कपिः रक्षोऽधिपतिनिर्दिष्टम् रक्षोऽधिपतिनिर्दिष्टम् ददर्शान्तःपुराग्रतः ददर्शान्तपुराकृतः रक्षोऽधिपतिनिर्दिष्टम् रक्षोऽधिपतिनिर्दिष्टम् ददर्शान्तःपुराग्रतः ददर्शान्तपुराकृतः स तदा तद्गृहम् दृष्ट्वा सतता तद्गृहम् दृष्ट्वा महाहाटकतोरणम् महाहाटकतोरणम् स तदा तद्गृहम् दृष्ट्वा सतता तद्गृहम् दृष्ट्वा महाहाटकतोरणम् महाहाटकतोरणम् रक्षोऽधिपतिनिर्दिष्टम् ददर्शान्तपुराकृतः सतता तद्गृहम् दृष्ट्वा महाहाटकतोरणम् राक्षसेन्द्रस्य विख्यातम् राक्षसेन्द्रस्य विख्यातम् अद्रिमूर्ध्नि प्रतिष्ठितम् अद्रिमूर्तिप्रतिष्ठितम् राक्षसेन्द्रस्य विख्यातम् राक्षसेन्द्रस्य विख्यातम् अद्रिमूर्ध्नि प्रतिष्ठितम् अद्रिमूर्तिप्रतिष्ठितम् पुण्डरीकावतंसाभिः पुण्डरीकावतंसाभिः परिकाभिः समावृतम् परिकाभिः समावृतम् पुण्डरीकावतंसाभिः पुण्डरीकावतंसाभिः परिकाभिः समावृतम् परिकाभिः समावृतम् राक्षसेन्द्रस्य विख्यातम् अद्रिमूर्तिप्रतिष्ठितम् पुण्डरीकावतंसाभिः परिकाभिः समावृतम् प्राकारावृतमत्यन्तम् प्राकारावृतमत्यन्तम् ददर्श स महाकपिः ददर्श स महाकपिः प्राकारावृतमत्यन्तम् प्राकारावृतमत्यन्तम् ददर्श स महाकपिः ददर्श स महाकपिः त्रिविष्टपनिभम् दिव्यम् त्रिविष्टपरिभम् दिव्यम् दिव्यनादविनादितम् दिव्यनादविनादितम् त्रिविष्टपनिभम् दिव्यम् त्रिविष्टपरिभम् दिव्यम् दिव्यनादविनादितम् दिव्यनादविनादितम् प्राकारावृतमत्यन्तम् ददर्श स महाकपिः
त्रिविष्टपरिभं दिव्यं दिव्यनादविनादितम् वाजिहेषितसङ्घुष्टम् वाजिहेषितसङ्गुष्टम् नादितं भूषणैस्तथा नादितं भूषणैस्तथा वाजिहेषितसङ्घुष्टम् वाजिहेषितसङ्गुष्टम् नादितं भूषणैस्तथा नादितं भूषणैस्तथा रथैर्यानैर्विमानैश्च रथैर्यानैर्विमानैश्च तथा गजहयैशुभैः तथा गजहयैशुभैः रथैर्यानैर्विमानैश्च रथैर्यानैर्विमानैश्च तथा गजहयैशुभैः तथा गजहयैशुभैः वाजिहेषितसङ्गुष्टम् नादितं भूषणैस्तथा रथैर्यानैर्विमानैश्च तथा गजहयैशुभैः वारणैश्च चतुर्दन्तैः वारणैश्च चतुर्दन्तैः श्वेताभ्रनिचयोपमैः श्वेताभ्रनिचयोपमैः वारणैश्च चतुर्दन्तैः वारणैश्च चतुर्दन्तैः श्वेताभ्रनिचयोपमैः श्वेताभ्रनिचयोपमैः भूषितं रुचिरद्वारम् भूषितं रुचिरद्वारम् मत्तैश्च मृगपक्षिभिः मत्तैश्च मृगपक्षिभिः भूषितं रुचिरद्वारम् भूषितं रुचिरद्वारम् मत्तैश्च मृगपक्षिभिः मत्तैश्च मृगपक्षिभिः वारणैश्च चतुर्दन्तैः श्वेताभ्रनिचयोपमैः भूषितं रुचिरद्वारम् मत्तैश्च मृगपक्षिभिः रक्षितं सुमहावीर्यैः रक्षितं सुमहावीर्यैः यातु दानैः सहस्रशः यातु दानैः सहस्रशः रक्षितं सुमहावीर्यैः रक्षितं सुमहावीर्यैः यातु दानैः सहस्रशः यातु दानैः सहस्रशः राक्षसाधिपतैर्गुप्तम् राक्षसाधिपतेर्गुप्तम् आविवेश गृहं कपिः आविवेश गृहं कपिः राक्षसाधिपतेर्गुप्तम् राक्षसाधिपतेर्गुप्तम् आविवेश गृहं कपिः आविवेश गृहं कपिः रक्षितं सुमहावीर्यैः यातु दानैः सहस्रशः राक्षसाधिपतेर्गुप्तम् आविवेश गृहं कपिः स हेमजाम्बूनदचक्रवालम् सहेमजाम्बूनदचक्रवालम् महार्हमुक्तमणिभूषितान्तम् महारमुक्तामणिभूषितान्तम् स हेमजाम्बूनदचक्रवालम् सहेमजाम्बूनदचक्रवालम् महार्हमुक्तमणिभूषितान्तम् महारमुक्तामणिभूषितान्तम् पराध्यकालागरुचन्दनाक्तम् पराध्यकालागरुचन्दनाक्तम् सरावणान्तःपुरमाविवेश सरावणान्तःपुरमाविवेश पराध्यकालागरुचन्दनाक्तम् पराध्यकालागरुचन्दनाक्तम् सरावणान्तःपुरमाविवेश सरावणान्तःपुरमाविवेश सहेमजाम्बूनदचक्रवालम् महारमुक्तामणिभूषितान्तम् पराध्यकालागरुचन्दनाक्तम् सरावणान्तःपुरमाविवेश इत्यार्षे श्रीमद् रामायणे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे लङ्कापुरी प्रवेशो नाम चतुर्थः सर्गः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः जानकीकान्तस्मरणम् जय जय राम राम